नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः अन्तिमः श्लोकः द्विसप्ततितमः श्लोकः अहमत्र पठामि। येषा भ्रामी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्दकालेऽपि ब्रह्मनिर्वाणमृच्छति। अथ श्लोकस्य पदच्छेदः। येषा भ्रामी स्थितिः पार्थ न येनां प्राप्य विमुह्यति स्थित्वा अस्याम् अन्धकाले अपि ब्रह्मनिर्वाणं ऋच्छति। अथ श्लोकस्य अन्वयः। भो पार्थ, येषा भ्रामी स्थितिः येनां प्राप्य न विमुह्यति अन्धकाले अपि अस्यां स्थित्वा ब्रह्मनिर्वाणं ऋच्छति। अन्ते श्लोकस्य सारांशश्च। इत्थं यः समस्तकामान् परित्यज्य आशा ममता अहङ्काररहितः सन् शान्तिमवाप्नोति सः ब्रह्मज्ञाननिष्ठां प्राप्नोति। ततः परं संसारदुरितानि तेन न अनुभूयन्ते। जीवितान्त्यकाले ब्रह्मनिष्ठां प्राप्नुवन् नरः ब्रह्मनिर्वाणं प्राप्नोति। इति द्वितीय अध्यायः समाप्तः। धन्यवादः।